श्रीगुरुभ्यो नमः। असत्कार्यवादी नैयायिकः पृच्छेत् कार्यस्य उत्पत्तेः पूर्वं सूक्ष्मरूपेण सत्वम् इत्यादिकं किमर्थं कल्पनीयं? भवता उच्यते उपादान उपादेय व्यवस्था एव न स्यात्, यत्किञ्चित् यस्य कस्यापि उपादानम् इति स्यात्, तादृशव्यवस्था तु अपेक्षते। तदर्थं कार्यस्य उत्पत्तेः पूर्वमपि सूक्ष्मरूपेण सत्वं वक्तव्यम् इति सत्कार्यवादी वदति। तदा असत्कार्यवादिना प्रष्टुं शक्यते, भोः एवम् एतदर्थम् एतद्व्यवस्थासिद्ध्यर्थं सूक्ष्मरूपम् अङ्गीकर्तव्यम् इति नास्ति, तत्र प्रागभावः इति एकः अङ्गीकर्तव्यः। उत्पत्स्यमानस्य प्रागभावः यत्र वर्तते तदेव उपादानकारणम् एवम् इति सुलभा कल्पना। उत्पत्तेः पूर्वं सत्वं मास्तु, तथापि इदमेव अस्य उपादानम् इति व्यवस्थापयितुं शक्यते। घटः उत्पत्तेः पूर्वं सूक्ष्मरूपेण वर्तते इति न, परन्तु घटस्य प्रागभावो वर्तते। कुत्र वर्तते? कपाले वर्तते। तदा पुनः प्रश्नः, इदम् इत्युक्ते प्रागभावमादाय व्यवस्था कर्तुं शक्यते इति सः चिन्तयेत्। घटस्य प्रागभावः कपाले एव अस्ति, तस्मात् कपालमेव घटस्य उपादानं, न तन्तुः। तन्तौ घटप्रागभावस्य अभावात् एवं। तर्हि प्रागभावाश्रयत्वम् उपादानता नियामकम् इति। तदा सत्कार्यवादी पृच्छति, घटस्य प्रागभावः कपाले एव वर्तते इत्यत्र किं नियामकं? भूतले अस्तु, तन्तौ अस्तु, यत्र कुत्रापि अस्तु इति। तर्हि सः इति वा तदपि तदेव तुल्यं प्रश्नः तुल्यः। पटस्यापि प्रागभावः, तर्हि घटादपि कपालादपि पटोत्पत्तिरपि भवतु इति प्रागभावः कुत्र कल्पनीयः इत्यत्र किं नियामकं? किमपि नियामकं नास्ति इति। तदा असत्कार्यवादी अपि तूष्णीं न तिष्ठति। असत्कार्यवादी अपि पृच्छेत्, भोः त्वया उत्पत्तेः पूर्वं कार्यस्य सूक्ष्मरूपम् अस्ति इति उच्यते, तत् सूक्ष्मरूपं कुत्र अस्ति इति कथं निर्णीयते? घटस्य सूक्ष्मरूपं तन्तौ अपि भवतु, उत्पत्तेः पूर्वं तादात्म्यं कुत्र कल्पनीयं? घटस्य तादात्म्यं कपाले अथवा मृद्येव घटस्य तादात्म्यं, न तु तन्तौ इत्यत्र का व्यवस्था? एवं तत् अस्मानपि प्रष्टुं शक्नोति सः। तदा सत्कार्यवादिना वक्तव्यं, तत्र व्यवस्था भवति, यतोहि तादात्म्यं खलु वयं स्वीकुर्मः, तादात्म्यं च उत्पत्तेः पूर्वमेव इति न, इदानीमपि वर्तते, कार्यकाले अपि अस्ति। तर्हि कार्यकाले येन पदार्थेन तादात्म्यम् अनुभूयते तस्मिन्नेव पदार्थे कार्य उत्पत्तेः पूर्वमपि तादात्म्यमस्ति। तर्हि कार्यकाले घटस्य मृत्तादात्म्यम् अनुभूयते, तर्हि मृद्येव उत्पत्तेः पूर्वं तादात्म्यमस्ति इति सुलभं कल्पनं। पटस्य तु तन्तुतादात्म्यम् अनुभूयते कार्यतादशायामपि, तर्हि तन्तुष्वेव पटस्य तादात्म्यम् इति अदृष्टकल्पनं न, इदानीमपि तद् अनुभूयते। तस्मात् तत्रैव सूक्ष्मरूपेण उत्पत्तेः पूर्वमप्यस्ति इति कल्पयितुं शक्यते। एवं कल्प्यते वा? तर्हि सः वक्तुं शक्नोति, मयापि एवमेव क्रियते। उत्पत्त्यनन्तरं कार्यस्य यत्र समवायः अनुभूयते तत्रैव प्रागभावः अस्ति उत्पत्तेः पूर्वं, अस्ति इति कल्प्यते। इदानीं यत्समवेतः पटः दृश्यते तत्रैव उत्पत्तेः पूर्वं प्रागभावः अस्ति। तर्हि तन्तुसमवेतः पटः इदानीं प्रतीयते, तत्रैव तन्तुष्वेव प्रागभावः, अन्यत्र न। एवं गच्छति। तर्हि तत् त्यक्तव्यं, ततः परं तत्र अवकाशो नास्ति, सोपि तूष्णीं भवति इति न।
एतत् सर्वं तेनापि एवं रीत्या एकया रीत्या कल्पयितुं शक्यते। तर्हि समवायं प्रकल्प्य भवता परिहारः क्रियते। समवायसम्बन्धः इति कश्चन सम्बन्धो वर्तते, तत्र तेन सम्बन्धेन सम्बद्धः यः पदार्थः तत्रैव प्रागभावोऽपि अङ्गीकर्तव्यः, न तु यत्र कुत्रापि। एवञ्च व्यवस्था सिद्ध्यति। इदञ्च पूर्वं यद् आपादनं कृतं तदपि आपादयितुं न शक्यते। यदि कार्यकारणयोः अत्यन्तभेदः स्यात् अश्वमहिषयोरिव, तर्हि अत्यन्तभेदः स्यात् तर्हि अश्वमहिषयोरिव भेदबुद्धिः स्यात्। अन्यः अश्वः महिषः अन्यः, सः अत्र अस्ति सः अत्र अस्ति इतिवत् कार्यमन्यत्र कारणमन्यत्र इत्यादिकं स्यात्। अश्वमहिषयोरिव भेदः अङ्गीक्रियेत तदा उच्यते। तथा तदपि आपादयितुं न शक्यते, यतोहि समवायः खलु अङ्गीकृतः। अत्यन्तभेदः इति द्वेधा। अत्यन्तभेदस्थलं नाम संयोगेन सम्बन्धः यत्र अस्ति तत्रापि अत्यन्तभेदो भवति, कालिकसम्बन्धादिस्थलेपि अत्यन्तभेदो भवति, समवायसम्बन्धस्थलेपि अत्यन्तभेदो भवति। परन्तु समवायसम्बन्धस्थले विशेषो वर्तते। किं समवायसम्बन्ध यत्र ययोः समवायसम्बन्धः तत्र यद्यपि अत्यन्तभेदस्तु वर्तते तथापि समवायिनं विहाय अन्यत्र समवेतं तिष्ठति इति नास्ति। समवायिन्येव समवेतं तिष्ठति, न तु अन्यत्र। अश्वस्तु अश्वमहिषयोः समवायसम्बन्धो नास्ति, तस्मात् अश्वः अन्यत्र महिषः अन्यत्र इति तिष्ठति इति भवति। एवञ्च अत्यन्तभेदः स्वीकृतः इत्यनेन तावन्मात्रेण एतत् सर्वम् आपादयितुं न शक्यते। समवायसम्बन्धः इति कश्चन सम्बन्धः वर्तते, तम् अङ्गीकृत्य वयं सर्वं व्यवस्थापयितुं शक्नुमः इति चेत् एतावद्दूरम् आगन्तव्यं मध्ये। तदा समवायकल्पनायामपि समवायस्य समवायिभिः सम्बन्धे अभ्युपगम्यमाने तस्यान्यः सम्बन्धः कल्पयितव्यः इत्यनवस्थाप्रसङ्गः, अनवस्थाभ्युपगमे च क्वचित् अनवस्थाभ्युपगमे च विच्छेदप्रसङ्गः इति। तर्हि समवायमेव दूषयति इदानीं साक्षात्। भवता समवायसम्बन्धम् अङ्गीकृत्य सर्वापि व्यवस्था क्रियते वा? तर्हि समवायम् एव दूषयामः। समवायसम्बन्धः इति सः सम्बन्धः एव दूषणीयः। कथम् इत्युक्ते पश्यतु, समवायकल्पनायामपि समवायस्य समवायिभिः सम्बन्धः अस्ति वा न वा इति प्रष्टव्यं। समवायसम्बन्धः समवायिनी वर्तते, एवं खलु? इदानीं घटकपालयोः समवायसम्बन्धः वर्तते। सः समवायसम्बन्धः कुत्र वर्तते? घटे कपाले च अस्ति। इदानीं समवायी इति तु समवेतमपि समवायी, अत्र समवायसम्बन्धः यत्र अस्ति सः समवायी इति अभिप्रायेण अत्र प्रयुक्तं। तर्हि समवायिनौ द्वौ, यद्यपि घटकपालौ इति वक्तव्यं। घटस्तु न तथा न, पश्यन्तु, अस्माभिः सामान्यव्यवहारे कपालं समवायी, घटः समवेतः इति उच्यते। एवं समवायस्य प्रतियोगी समवेतः, समवायस्य अनियोगी समवायी इति उच्यते। सः अन्यो व्यवहारः। तत् व्यवहारसौकर्याय शब्दद्वयं प्रयुज्यते तावदेव। वस्तुतस्तु समवायः अस्य अस्ति इति समवायी इत्येव। समवायः अस्य अस्ति इत्युक्ते कपालेपि समवायः अस्ति, घटेपि समवायः अस्ति, समवायसम्बन्धेन सम्बद्धौ इति। तस्मात् अनेन अभिप्रायेण घटकपालयोरुभयोरपि समवायित्वव्यवहारेपि दोषो नास्ति। अभिप्रायः ज्ञातव्यः तावदेव। इदानीं भाष्यकारैः तथा व्यवहृतं तावदेव। तर्हि समवायः कयोः समवायः? घटकपालयोः समवायः। तर्हि घटः कपालम् एतद्वयं समवायिनौ इति स्वीकर्तव्यं। तर्हि समवायकल्पनायामपि समवायसम्बन्धः इति कश्चन सम्बन्धः स्वीक्रियते चेदपि पृच्छामः, समवायसम्बन्धस्य समवायसम्बन्धः कुत्र अस्ति? समवायिषु वर्तते, समवायिनोः वर्तते। द्वयोः समवायिनोः मध्ये समवायसम्बन्धः अस्ति। तर्हि समवायिभिः सह समवायस्य अन्यः सम्बन्धः स्वीकर्तव्यो वा न वा? स्वरूपसम्बन्धः इति उच्यते। तद्वक्तुमेव पृच्छति, सः स्वीक्रियते वा न वा इति। यदि न स्वीक्रियते तर्हि अन्यः क्लेशः, यदि स्वीक्रियते तर्हि अनवस्था भवति। सः स्वरूपसम्बन्धोऽपि सम्बन्धः, सः पुनः केन सम्बन्धेन?
स्वरूपमेव सम्बन्धः इत्युक्ते पुनः अन्यः प्रश्नः भविष्यति। स्वरूपमेव सम्बन्धः इत्युक्ते तदुपरि अन्ये प्रश्नाः क्रियन्ते। इदानीं स्वरूपसम्बन्धः इति नोक्तं, तत् ग्रन्थक्रमेण नागतं, पश्यामः। स्वरूपसम्बन्धः इत्यपि नोक्तं। प्रथमतः सम्बन्धः कश्चन अङ्गीक्रियते इति पक्षे अनवस्था आपाद्यते। समवायसम्बन्धकल्पनायामपि समवायस्य समवायिभिः सम्बन्धे अभ्युपगम्यमाने तस्य इत्युक्ते तस्य अन्यः सम्बन्धः न समवायस्य समवायिभिः सह कः सम्बन्धः? स्वरूपसम्बन्धः। तस्य स्वरूपसम्बन्धस्य कः सम्बन्धः? अन्यः सम्बन्धः। तस्य पुनः कः सम्बन्धः? अन्यः सम्बन्धः इत्युच्यमाने। तस्य अन्यः सम्बन्धः, अन्यः इति पदद्वयम्, अन्यः सम्बन्धः कल्पयितव्यः। सम्बन्धत्वादेव अन्यः सम्बन्धः कल्पयितव्यः। समवायस्तु सम्बन्धः, सम्बन्धः सर्वोपि सम्बन्धोपि अन्यं सम्बन्धम् अपेक्षते इति खलु आगतं। समवायस्य स्वरूपसम्बन्धः अपेक्षते इत्युक्ते सम्बन्धस्यापि अन्यः सम्बन्धः अपेक्षते इत्युच्यते चेत् तस्यापि अन्यः सम्बन्धः इत्येवम् अनवस्थाप्रसङ्गः। अनभ्युपगम्यमाने च विच्छेदप्रसङ्गः। तत्र समवायस्य अनवस्थां वारयितुं किं कर्तव्यं? अनवस्थां वारयितुं किं कर्तव्यम् इति पृष्टे सम्बन्धो मास्तु इति वक्तव्यं। समवायस्तु स्वयमेव सम्बन्धः खलु, सम्बन्धस्य पुनः अन्यः सम्बन्धो न अपेक्षते इति वदामः। इत्युक्ते दृष्टानुसारी कल्पना नास्ति इयं। एतावत्पर्यन्तं किम् उक्तं? समवायः समवायिषु वर्तते चेत् केनचित् सम्बन्धेन वर्तते इति खलु वक्तव्यं। वर्तते परन्तु सम्बन्धो नास्ति, व्याहतम् इति खलु आयाति। वर्तते चेत् सम्बन्धः इति वक्तव्यं। सम्बन्धेन केनचित् सम्बन्धेन एव वर्तते, विशिष्टबुद्धिनियामकत्वं सम्बन्धत्वं। तर्हि समवायिषु समवायस्य वैशिष्ट्यं प्रतीयते वा न वा? समवायिषु समवायिनोः अथवा समवायिषु समवायस्य समवायिषु समवायस्य तन्तुषु पटसमवायस्य तन्तुषु इति न तन्तुपटयोः तथा वक्तव्यं। समवायसम्बन्धः येषां सम्बन्धः तेषु समवायस्य वृत्तित्वमस्ति, सम्बन्धो नास्ति इत्युक्ते विच्छेद एव स्यात्। इत्युक्ते सम्बन्धो नास्ति इत्यस्य अर्थः कः? विच्छिन्नम् इत्यर्थः, एवं खलु। तेन सह मम कोऽपि सम्बन्धो नास्ति इत्युक्ते विच्छिन्नम् इत्यर्थः। एवञ्च समवायस्य समवायिनि सम्बन्धो नाङ्गीक्रियते। समवायिनोर्मध्ये समवायः वर्तते परन्तु सम्बन्धो नास्ति इत्युक्ते विच्छिन्नम् इति भवति। तर्हि सम्बन्धो वक्तव्यः। पुनः तत्रापि स एव प्रश्नः कर्तव्यः, यः समवायस्य समवायिनि सम्बन्धः सोऽपि तत्र वर्तते वा न वा? केन सम्बन्धेन इति पृष्टे पुनः अनवस्था एव भवति। स्वरूपम् इति कथनेन प्रयोजनं नास्ति। स्वरूपसम्बन्धोऽपि अन्ततो गत्वा प्राचीनैस्तथा उक्तं स्वरूपमेव सम्बन्धः न समवायिस्वरूपं। तत्र विकल्पः क्रियते, तदा स्वरूपं नाम कोऽर्थः? किं समवायिस्वरूपं वा समवेतस्वरूपं वा समवायस्वरूपं वा इति अनेकधा विकल्प्य तस्य खण्डनादिकम् उक्त्वा किं कृतमस्ति नव्यैः? स्वरूपसम्बन्धो नाम अतिरिक्त एव, अतिरिक्त इत्यङ्गीकृतं। स्वरूपमेव सम्बन्धः इति न, तत् त्यक्तव्यम्, आपतितमेव अस्ति। कस्य स्वरूपम् इत्युच्यमाने अनेकाः आपत्तयः भवन्ति। समवायिनस्वरूपं वा समवेतस्य स्वरूपं वा समवायस्य स्वरूपं वा इत्यत्र क्लेशो भवति। अतः स्वरूपसम्बन्धः इति शब्दमात्रं सोऽपि कश्चन अतिरिक्तसम्बन्धः इत्येव। सः तत्र स्वरूपसम्बन्धः ययोः स्वरूपसम्बन्धः तत्र सः स्वरूपसम्बन्धः तत्र वर्तते वा न वा? एवं रीत्या प्रश्नाः क्रियन्ते चेत् अनवस्था एव। समाधत्ते इत्यस्य किमपि समाधानं नास्ति। अगत्या
इति उच्यते खलु अगत्य क्वचित् तथा सम्बन्धं विनापि वर्तते इति स्वीक्रियते इति उच्यते स्वरूपसम्बन्धस्तु अगत्य अगत्य किं वक्तव्यं स्वरूपसम्बन्धस्तु अगत्य सम्बन्धान्तरं विनैव सम्बन्धिनि सम्बध्यते स्वरूपसम्बन्धो नाम सम्बन्धान्तरं विनैव सम्बन्ध विशिष्टबुद्धिनियामकत्वं स्वरूपसम्बन्धत्वम् इति लक्षणं कुर्मः इति कोऽर्थः इदम् अत्र गृहीतव्यम् अगत्य इति शब्दः एकः आगच्छति खलु एवं बहुत्र आगच्छति विचारे किञ्चित् दूरं गत्वा अगत्य स्वस्यैव स्वाश्रितत्वम् अङ्गीक्रियते अयमेव अनिर्वचनीयतावादः इति तर्हि अद्वैतिनां मार्गे आगतः कश्चित् नियमः भवता कल्पितः सर्वं दृष्टानुसारेण व्यवस्थापयिष्यामि इति प्रतिज्ञां कृत्वा उपविष्टः वाक्यार्थाय क्वचित् गत्वा एतत्तु अवश्यं तत्र न प्रष्टव्यम् इदमेव उच्यते बहु दूरं भवान् व्यवस्थापयति क्वचित् गत्वा सः नियमः त्यक्तव्यः आपद्यते इदमेव अनिर्वचनीयत्वं संसारस्य इति यदि स्थितिः सा एव तर्हि किं भवता किम् उच्यते मया किमपि नोच्यते मया अत्र भवदीयव्यवस्था सम्यक् न मया अन्या व्यवस्था क्रियते इति वक्तुम् अहम् आगतो न सर्वत्रापि इयमेव स्थितिः इति वक्तुम् आगतः तद् मम अनुगुणं संसारस्य मायिकत्वं वक्तुं यथा स्थितं किञ्चित् आदाय अस्माभिः व्यवहारः क्रियते खलु क्रियताम् अवश्यं क्रियताम् सर्वोपि व्यवहारः प्रवर्त्यतां परन्तु सर्वम् आन्तं सुनिरूपम् इति न मन्तव्यं क्वचित् तस्य सर्वस्यापि नियमस्य क्वचित् भङ्गो भवत्येव अगत्या किञ्चित् आश्रियते इति तु शास्त्रं न अगत्या तथा सः नियमः मया त्यज्यते तावदेव तर्हि यावद्दूरं सः नियमः परिपाल्यते तावद्दूरं परिपालयामः तावदेव इदमेव आगतं कार्यकारणभावः निर्वचनीयः इत्येव आगतं एवञ्च सत्कार्यवाद असत्कार्यवादयोः सत्कार्यवादिनः केचन असत्कार्यवादिनः केचन अनयोर्मध्ये कलहः किमर्थं सम्पाद्यते अद्वैतिना इत्युक्ते अन्ततो गत्वा सत्कार्यवादं तथा दृढीकर्तव्यः असत्कार्यवादः इति कृत्वापि न अनिर्वचनीयतायां पर्यवसानं कर्तुमेव तथा च बहु न अभिनिवेष्टव्यं ब्रह्मकारणवादः मया त्यज्यते कुतः लोकदृष्टानुसारेण अयं न्यायः ब्रह्मकारणवादो व्यवस्थापयितुं न शक्यते इति तत्र आक्रोशं करोति खलु तर्हि लोकदृष्टन्यायाः के भवता स्वीकृताः वर्तन्ते व्यवस्थाप्यतां तदनुसारेण इति सः प्रष्टव्यः यदा व्यवस्थापनम् आरभ्यते तदानीम् एवम् एतादृशाः क्लेशाः भवन्ति इत्येव तात्पर्यं पश्यामः एवञ्च अनवस्था अनभ्युपगम्यमाने च विच्छेदप्रसङ्गः तत्र सम्बन्धो मास्तु इत्युच्यते चेत् विच्छेदः स्यात् अथ समवायः स्वयं सम्बन्धरूपत्वात् अनपेक्षैव अपरं सम्बन्धं सम्बध्यते पश्यतु भोः समवायस्य तु सम्बन्धान्तरं किम् इति प्रश्नो न कर्तव्यः स्वयं सम्बन्धः खलु सम्बन्धस्य कः सम्बन्धः इति प्रश्न एव युक्तः सम्बन्धस्य कः सम्बन्धः इति प्रश्न एव युक्तः अतः समवायः स्वयं सम्बन्धरूपत्वात् अनपेक्षैव अपरं सम्बन्धं सम्बध्यते सम्बन्धान्तरम् अनपेक्षैव सम्बध्यते इति अस्तु स्वरूपसम्बन्धः इति मया नोच्यते इति कश्चित् वदेत् समवायस्यापि स्वरूपसम्बन्धो वर्तते इति नास्तु सम्बन्धरूपत्वात् सम्बन्धान्तरम् अनपेक्षैव सम्बध्यते इत्यस्तु तदा खण्डयति संयोगोऽपि तर्हि स्वयं सम्बन्धरूपत्वात् अनपेक्षैव समवायं सम्बध्येत भवता संयोगसम्बन्धस्य समवायसम्बन्धः वर्तते इति उच्यते संयोगसम्बन्धः संयोगिनी समवायसम्बन्धेन वर्तते इति भवतां पक्षः वर्तते तदपि किमर्थम् उच्यते संयोगोऽपि स्वयं सम्बन्धरूपः इति कृत्वा सम्बन्धश्चेत् सम्बन्धान्तरं नापेक्षते इति भवतां नियमो वा तर्हि संयोगोऽपि सम्बन्धः तस्य सम्बन्धान्तरं नापेक्ष्येत अनपेक्षैव समवायं सम्बध्येत तत्र भाष्यकारे तत्र स्थापितं वस्तुगत्या एतदुपरि किञ्चित् कोटिद्वयं गन्तुं शक्यते तत्र संयोगः समवायश्च नैयायिकः एवं वदेत्
संयोगं दृष्टान्तीकृत्य भवता आपादनं कृतं संयोगोऽपि सम्बन्धः सम्बन्धस्य सम्बन्धान्तरं न अपेक्षते इत्युच्यते चेत् संयोगस्य अपि न अपेक्ष्येत इति तथा न संयोगस्य संयोगिनी समवायसम्बन्धेन वृत्तित्वम् इति मया कुतः स्वीक्रियते सम्बन्धत्वात् न किन्तु गुणत्वात् संयोगस्य गुणत्वात् गुणस्य गुणिनि समवायः अपेक्षते एवञ्च संयोगः गुणः इति कृत्वा गुणस्य गुणिनि समवायसम्बन्धेन गुणगुणिनोः समवायः इति कृत्वा संयोगः गुणः इति कृत्वा तस्य संयोगिनि समवायसम्बन्धः अपेक्षते सम्बन्धः इति कृत्वा सम्बन्धान्तरम् अपेक्षते इति न गुणत्वात् सम्बन्धान्तरम् अपेक्षते समवायस्तु न गुणः किन्तु पदार्थान्तरं तस्मात् तस्य सम्बन्धान्तरं न अपेक्षते इति तस्य तार्किकस्य कोटिः तदा वक्तव्यम् एवं न एतन्न तत्र गुणत्वात् सम्बन्धः अपेक्षते इति न वक्तव्यं गुणत्वात् समवायिकारणम् अपेक्षते इत्येव वक्तव्यम् अवगतं खलु संयोगः गुणः गुणश्चेत् गुणी अपेक्षते गुणश्चेत् सम्बन्धः अपेक्षते इति अयुक्तं तद्वदतु तदस्तु नाम अपेक्षा का इति वक्तव्यं गुणत्वकृता या अपेक्षा गुणत्वकृता अपेक्षा का सम्बन्ध अपेक्षा इति न आश्रय अपेक्षा वर्तते गुणश्चेत् आश्रय अपेक्षा वर्तते गुणिनः अपेक्षा वर्तते तर्हि गुणस्य गुणिनि वृत्तित्वाय कश्चित् सम्बन्धः अपेक्षते इति कृत्वा सम्बन्धापेक्षा अवगतं खलु गुणत्वात् साक्षात् सम्बन्धापेक्षा न गुणत्वात् गुण्यपेक्षा गुणिनि वृत्त्यर्थं सम्बन्धापेक्षा एवं वक्तव्यम् एवं खलु वक्तव्यम् अस्य अर्थः कः इत्युक्ते यः कोऽपि वृत्तिपदार्थः वर्तनाय सम्बन्धम् अपेक्षते इत्येव सः गुणो वा द्रव्यं वा इति न यः कोऽपि पदार्थो भवतु सः वृत्तिपदार्थश्चेत् कुत्रचित् वर्तते इति अपेक्षते धर्मः इति वदामः धर्मश्चेत् सः कश्चन धर्मः अन्यत्र विद्यमानो धर्मो नाम विद्यमानपदार्थः क्वचित् विद्यमानपदार्थश्चेत् यत्र विद्यते तत्र वर्तनाय वृत्तिदानियामकः सम्बन्धः अपेक्षते इत्येव वक्तव्यं गुणो वा द्रव्यं वा अन्यपदार्थो वा इति न तर्हि समवायोपि समवायिषु वर्तमानः पदार्थः खलु सः गुणो मा भूत् समवायो नाम कश्चित् पदार्थो वर्तते सः समवायिषु वर्तमानपदार्थः खलु समवायिषु समवायः समवायिनां धर्मः समवायः तर्हि धर्मत्वात् केन सम्बन्धेन तस्य धर्मत्वं नाम वृत्तित्वकृता अपेक्षा सम्बन्धापेक्षा समवायः समवायिषु वर्तते वा तर्हि सम्बन्धापेक्षा अस्ति केन सम्बन्धेन वर्तते इति झटिति चोद्यम् आगच्छति तस्मात् वर्तमानानां सर्वेषां पदार्थानां वृत्तिदानियामकः सम्बन्धः अपेक्षते एव समवायोपि वृत्तिपदार्थः तर्हि वृत्तिदानियामकसम्बन्धः अपेक्षते इति अनपेक्षैव सम्बन्धं समवायः सम्बध्यते इति अवश्यं वक्तुं न शक्यते तर्हि किं भवति कश्चित् अन्यः सम्बन्धो वक्तव्यः उच्यते च भवता स्वरूपसम्बन्धः इति स्वरूपसम्बन्धस्यापि इयमेव स्थितिः सः वर्तमानपदार्थो वा न वा वृत्तिपदार्थो वा अवृत्तिपदार्थो वा आकाशादिवद् अवृत्तिपदार्थः इति न स्वरूपसम्बन्धोऽपि वृत्तिपदार्थः केन सम्बन्धेन वर्तते कालिकसम्बन्धेन इति न वक्तव्यं कालिकसम्बन्धेन यत्र कुत्रापि भवति अत्रैव वर्तते इति न स्यात् व्यवस्था न स्यात् अत्रैव वर्तते इति वक्तुं कः सम्बन्धः वक्तव्यः सम्बन्धान्तरमित्युच्यते चेत् अनवस्था तत्र तु सम्बन्धान्तरं नापेक्षते अगत्या एवम् आश्रियते इत्युक्ते अनिर्वचनीयतावादः अनिर्वचनतावादपादसेवा गतिस्तयोः इति खण्डनखण्डकाद्यकारिका अगत्या आश्रियते इति एकः शब्दः आगतश्चेत् मम सुहृत् भवान् आगतः अद्वैतमार्गे आगतः इत्येव नियामकं नास्ति अनियोगिस्वरूपं वा प्रतियोगिस्वरूपं वा सम्बन्धस्वरूपं वा तत्र अन्येपि दोषाः उच्यन्ते तस्यैव स्वरूपं चेत् तद्ग्राहकेण प्रमाणेन इदमपि गृह्येत तद्ग्राहकेण इन्द्रियेण ग्रहणं स्यात् एवं भवति
आकाशशब्दयोः यः समवायः शब्दसमवायस्य आकाशेन सह यः स्वरूपसम्बन्धः सः स्वरूपसम्बन्धः शब्दसमवायरूपश्चेत् शब्दसमवायः श्रोत्रेन्द्रियेण गृह्यते शब्दो गृह्यते च शब्दसमवायोपि गृह्यते इति पक्षे गगनमपि गृह्येत इत्यादि किमपि आपादनं वर्तते तद्विषये समवायिस्वरूपत्वपक्षे अन्यानि बहूनि आपादनानि भवन्ति तत् खण्डयित्वैव नव्यैः स्वरूपसम्बन्धो नाम अतिरिक्तः अवश्यं वक्तव्यः स्वरूपसम्बन्धः इति संज्ञामात्रं स्वरूपमेव सम्बन्धः इति अर्थः नास्ति इति नव्यैः व्यवस्थापितं ते एव व्यवस्थापितवन्तः अस्माभिः तत्र वक्तव्यमेव नास्ति अनवस्था तु स्वीकृता इति न अगत्य तत्र पर्यवसानं कल्पितं नाम तावदेव अथ समवायः स्वयं सम्बन्ध इदं जातं खलु अथ समवायः स्वयं सम्बन्धरूपत्वात् अनपेक्षैव सम्बन्धं सम्बध्यते संयोगोऽपि तर्हि स्वयं सम्बन्धरूपत्वात् अनपेक्षैव समवायं सम्बध्येत इति उक्त्वा भाष्यकारैः स्थापितम् अस्माभिः इतोपि किञ्चित् अग्रे गतं रत्नप्रभायाम् अस्ति तादात्म्यप्रतीति इदम् अयं वादः अपि तत्रैव उपेक्षितः तादात्म्यप्रतीतेश्च द्रव्यगुणादीनां समवायकल्पनानर्थक्यम् इति तादात्म्यप्रतीतेश्च तादात्म्यं प्रतीयते खलु भोः एतावद्दूरं भवता सह वादोऽपि न कर्तव्यः वस्तुगत्या समवायः इति किमर्थं सम्बन्धान्तरं कल्पनीयं तादात्म्यं प्रतीयते मृद्घटः तन्तवः पटः आदानविदानवन्तस्तन्तवः पटः तन्तव एव पटरूपेण तिष्ठति इति सम्यक् तादात्म्यं प्रतीयते तादात्म्ये प्रतीयमाने किमर्थं समवायः इति नूतनं सम्बन्धं कल्पयति भवान् यतोहि समवायस्तु भिन्नयोः सम्बन्धः तादात्म्यमेव प्रतीयते तस्यां दशायां समवायः इति सम्बन्धं किमर्थम् आनयति भिन्नयोरेव खलु सः सम्बन्धः तस्मात् नीलो घटः इत्येव पर्याप्तं नीलो घटः इति प्रतीतिरेव तादात्म्यप्रतीतिः इयमपि तादात्म्यप्रतीतिरेव नीलो घटः इत्यपि तादात्म्यप्रतीतिरेव कुतः नीलशब्दस्य नीलवान् इति खलु अर्थः एवं न नीलवतः घटस्य च तादात्म्यं प्रतीयते खलु तस्यां प्रतीतौ नीलस्यापि तादात्म्यं प्रतीयते गुणस्य प्रतीयते न प्रतीयते वा न प्रतीयते गुणत्वेन रूपेण गुणस्य न प्रतीयते इति परन्तु तदपि तादात्म्यस्थलमिति पश्चात् सङ्गृह्यते तावदेव यद्यपि भवदुक्तरीत्या सम्यगेव मृद्घटः इत्यत्र मृद्घटयोः उपादान उपादेयोः यथा तादात्म्यप्रतीतिः एवम् अस्ति द्रव्यगुणयोः उपादानोपादेयभावः अस्ति ईषत्प्रतीतौ वैलक्षण्यमस्ति सम्यगेव तथापि क्वचित् तादात्म्ये सिद्धे तदेव तादात्म्यम् अन्यत्रापि कल्प्यते अङ्गीक्रियते इत्येव यतोहि अत्यन्तभिन्नत्वम् इति वक्तुं यथा अश्वमहिषयोर्भिन्नत्वं तादृशं तु नास्ति एव गुणगुणिनोरपि नास्ति खलु तदेव एवं तत्रैव विद्यमानः गुणः इत्येव तत्रापि गुणत्वेन रूपेण पृथक् एकं पदार्थं प्रकल्प्य नैयायिकेन समवायः उच्यते तत्रापि तादात्म्यस्थलमेव इति तादात्म्यवादिनां तत्र तदपि सङ्गृह्यते इत्येव तादात्म्ये क्वचित् सिद्धे तेनैव अन्यत्रापि निर्वाहसम्भवे तदेव सङ्गृह्यते इत्येव तस्य अनुमानानि सन्ति तदर्थं गुणगुणिस्थले यद्यपि प्रतीतौ ईषद् वैलक्षण्यमस्ति अङ्गीकुर्मः तादात्म्यप्रतीतेश्च इदानीं द्रव्यगुण उपादान उपादेयोः स्थलं प्रथमतः स्वीकुर्मः तदनुसारेण अन्यत्र स्वीकर्तव्यं तादात्म्यप्रतीतेश्च द्रव्यगुणादीनां समवायकल्पनानर्थक्यं गुणतादात्म्यप्रतीतिः इत्यनेन नीलो घटः इति प्रतीतिरेव ग्राह्या नीलो घटः इति प्रतीतिरेव ग्राह्या नैयायिकेनापि नीलवतः
घटत्ववतश्च अत्यन्त ऐक्यम् उच्यते। एवं खलु नीलवतः घटस्य अत्यन्त ऐक्यम् उच्यते, न तु तादात्म्यं। घटस्य घटेन सह वा न अवस्थाभेदमापन्नयोः अत्यन्त ऐक्यं नास्ति। अवस्थाभेदमापन्नयोः एवम् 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 अत्र नैयायिकेन उच्यमाना अभेदप्रतीतिः नीलवतः घटस्य च अभेदप्रतीतिः नीलगुणस्य घटस्य च तादात्म्यं विना अनुपपन्ना। एवं तर्काः वर्तन्ते तद्विषये। तादात्म्यप्रतीतेश्च द्रव्यगुणादीनां समवायकल्पनानर्थक्यं कथञ्च कार्यम् अवयविद्रव्यं कारणेषु अवयवद्रव्येषु वर्तमानं वर्तेत। इदानीं विशिष्टः खण्डनप्रकारः आरभ्यते। एतावत्पर्यन्तम् आपाततः उक्तमित्येव, सोऽपि किञ्चित् वदेत् तत्र समाधानं तस्यापि रीत्या भवति। आपाततः इति न, तथापि सोऽपि किञ्चित् समाधानं कर्तुं शक्नुयात् कयाचित् रीत्या। अग्रे पश्यन्तु, समवायकल्पना अनर्थक्यम् इति उक्तम्। अनन्तरं समवायकल्पनायाम् अनर्थक्यमात्रं न, दोषोऽपि भवति। समवायो नाम भिन्नयोः सम्बन्धः इति स्वीक्रियते। अवयव अवयविनोर्भेदं स्वीकृत्य खलु समवायसम्बन्धः कल्पनीयः। तर्हि बहवः प्रश्नाः आयान्ति। अवयव अवयविनोः भिन्नयोः सम्बन्धः समवायः इति भवतां वादः। तर्हि अवयवावयविनोर्भेदं स्वीकृत्य समवायसम्बन्धेन सम्बध्यमानत्वम् इति भवता वक्तव्यम्। एवं यदि उच्यते तर्हि अनेकविधाः अनर्थाश्च भवन्ति इति इतः परं तर्कः आरभ्यते तस्य खण्डनाय। पश्यन्तु, कथञ्च कार्यम् अवयविद्रव्यं कारणेषु अवयवद्रव्येषु वर्तमानं वर्तेत उच्यताम् इति। कार्यम् अवयविद्रव्यं अवयविद्रव्यं कार्यं घटः, सः कारणेषु अवयवद्रव्येषु कपालेषु वर्तमानं कथं वर्तेत। कार्यम् अवयविद्रव्यं पटः कारणेषु तन्तुषु वर्तते, वर्तमानं सत् कथं वर्तेत इति उच्यताम्। उच्यते अग्रे प्रश्नः अस्ति, किं समस्तेष्ववयवेषु वर्तेत उत प्रत्यवयवम्। वक्तव्यं खलु, समस्तेषु सर्वेषु तन्तुषु एकः पटः वर्तते वा अथवा प्रतितन्तु पटः वर्तते वा। प्रतितन्तु प्रत्येकं पटः अस्ति वा। भवता किं वक्तव्यं, समस्तेषु तन्तुषु एकः अवयवी पटो वर्तते, अङ्गीकृतं। तदा आपत्तिः दीयते, यदि तावत् समस्तेषु वर्तेत तर्हि अवयव्यनुपलब्धिः प्रसज्येत। समस्तावयवसन्निकर्षस्य अशक्यत्वात् तत्र किं वक्तव्यं, समस्तेषु अवयवेषु व्यासज्य वर्तते पटः इति वक्तव्यं। समस्तेषु तन्तुषु व्यासज्य वर्तते, प्रत्येकं वर्तते इति स्वीकारे अन्यः क्लेशः। प्रत्येकं न वर्तते यस्य अर्थः कः, व्यासज्य वर्तते इति अर्थः। सर्वेषु तन्तुषु एकः पटः व्यासज्य वर्तते इति वक्तव्यं। तर्हि अयं नियमः अस्ति, व्यासज्यवर्तमानानां पदार्थानां प्रत्यक्षं प्रति यावदवयवप्रत्यक्षं कारणम्। अयं नियमः अस्ति। यावदवयवप्रत्यक्षं विना व्यासज्यवृत्तिपदार्थः, यावदाश्रयप्रत्यक्षं विना व्यासज्यवृत्तिपदार्थः न प्रत्यक्षी भवति। द्वित्वं बहुत्वं तत्र त्रित्वम् इति संख्या, द्वित्वम् इति संख्या, द्वयोः प्रत्यक्षं विना द्वित्वस्य प्रत्यक्षं न भवति, त्रयाणां प्रत्यक्षं विना त्रित्वस्य प्रत्यक्षं न भवति। तर्हि व्यासज्यवर्तमानानां पदार्थानां प्रत्यक्षं प्रति यावदाश्रयप्रत्यक्षं कारणम् इति नियमो वर्तते। तर्हि यदि सर्वेषु अवयवेषु सर्वेषु तन्तुषु पटो व्यासज्य वर्तते तर्हि सर्वेषां तन्तूनां प्रत्यक्षं विना पटस्य प्रत्यक्षं न स्यात्। न भवति, अवश्यं न भवति। अयं पटः भवता दृश्यते खलु, अयं पटः अत्रापि अस्ति, अत्र मम पृष्ठभागेपि अयं पटः वर्तते, तत्र विद्यमानैः तन्तुभिः सह भवता सन्निकर्षः अस्ति वा।
अत्र ये भागाः दृश्यन्ते अत्रैव खलु सन्निकर्षः वर्तते तर्हि अस्मिन् पटे यावद्भिः तन्तुभिः अयं पटः आरब्धः तेषु सर्वेषु पटेषु तेषु सर्वेषु तन्तुषु भवतः सन्निकर्षो न भवति अन्ततो गत्वा एवं स्थापितश्चेदपि कैश्चित् भागैः सह तन्तुभिः सह सन्निकर्षो न भवति अनुमीयते इत्युक्ते प्रत्यक्षं न भवति इत्यर्थः कथं नियमः कल्पितः यावद् आश्रये प्रत्यक्षं विना अवयवे प्रत्यक्ष आश्रितस्य प्रत्यक्षं न भवति तर्कः अवगतः तर्हि अयं नियमः कल्पितः अस्ति सः नियमः त्यज्यताम् इति वक्तुं न शक्यते सः नियमः समीचीनो वर्तते न हि बहुत्वं समस्तेषु आश्रयेषु वर्तमानं व्यस्ताश्रयग्रहणेन गृह्यते बहुत्वसङ्ख्या समस्तेषु आश्रयेषु वर्तमानं यत्किञ्चित् आश्रयग्रहणेन बहुत्वं न ग्रहीतुं शक्यते न शक्यते न बहुत्वं नाम संख्याविशेषः विवक्षितः यथा कथञ्चित् बहुत्वमिति न त्रित्वं चतुष्टवम् एवं रीत्या बहुत्वं तत् बहु वर्तते इति वक्तुं यथा कथञ्चित् गृह्यते चेत् पर्याप्तं तथा न बहुत्वमिति संख्याविशेषस्तु समस्तेषु आश्रयेषु वर्तते यावदाश्रयेषु व्यासज्य वर्तते तावताम् आश्रयाणां प्रत्यक्षं विना न गृह्यते परन्तु यावद्भिः तन्तुभिः आरब्धः अयं पटः भवति तावतां तन्तूनां प्रत्यक्षं विनापि पटप्रत्यक्षी भवति इत्यस्माकम् अनुभवः तर्हि अनेके दोषाः प्रत्येकस्मिन् तन्तौ एकैकपटो वर्तते इत्युक्ते तदेव अग्रे अथ अवयवशः समस्तेषु न इदानीम् अन्या एका कल्पना क्रियते समीचीना एका नूतना कल्पना अवयवशः समस्तेषु वर्तेत इति प्रत्येकं वर्तते इति न प्रत्येकं वर्तते इत्युक्ते बहुविधाः दोषाः भवन्ति एकैकस्मिन् तन्तौ एकैकपटः इति केनापि नोच्यते तर्हि किं कर्तव्यम् अवयवशः समस्तेषु वर्तेत यथा पश्यन्तु अथ अवयवशः समस्तेषु वर्तेत तदाप्यारम्भकावयवं व्यतिरेकेण अवयविनः अवयवाः कल्प्येरन् यैः आरम्भकेषु अवयवेषु अवयवशः अवयवी वर्तेत कोशावयवं व्यतिरिक्तैर् हि अवयवैरसि कोशं व्याप्नोति किमुक्तं ज्ञायते वा तत्र इदम् उदाहरणं स्वीकृत्य चिन्तयामः असिः कोशे स्थापितः खड्गस्य कोशः नाम एवं राज्ञां चित्रेषु भवति खलु एवं किञ्चित् स्थाप्यते सः कोशः असेः कोशः खड्गस्य कोशः इदानीं कोशः अन्यः असिः अन्यः असिः यदा कोशे स्थाप्यते कथं तर्हि तत्र कोशे तत् सम्यक् दृढतया सम्बद्धं तत् तिष्ठति अत एव असिकोशस्थलं गृहीतम् एवं सम्यक् सम्बद्धं तिष्ठति खलु तत् तत्र टैट् इत्युच्यते खलु टैट् रूपेण तिष्ठति तत् तदर्थं सः दृष्टान्तः आनीतः तत्र किं भवति यदा असिः कोशे तिष्ठति कोशे किं कोशस्य अनेके अवयवाः सन्ति प्रत्येकम् अवयवेषु व्यासज्य वर्तते वा अथवा कोशस्य एकैकस्मिन् अवयवे असिः तिष्ठति वा इति पृष्टे उभयमपि न कोशे असिः तिष्ठति सम्यक् एवं अन्तः प्रविश्य तिष्ठति तत्र कोशस्य प्रत्येकम् अवयवे असिः तिष्ठति वा अथवा कोशे समस्तेषु अवयवेषु व्यासज्य वर्तते वा उभयमपि न इति वक्तव्यं तर्हि कथं वक्तव्यम् अवयवशः समस्तेषु वर्तेत इति वक्तव्यम् अवयवशः समस्तेषु वर्तेत इत्यस्य अयमर्थः कोशस्य एकैकः अवयवः असेः एकैकेन अवयवेन सम्बद्धः असेः अग्रभागः कोशस्य अग्रभागेन असेः मध्यभागः कोशस्य मध्यभागेन असेः आरम्भभागः कोशस्य आरम्भभागेन एवं समीचीनम् अयमेव अर्थः अवयवशः समस्तेषु वर्तेत इत्यस्य तद्वत् यदि भवान् कल्पनां करोति पटः इति कश्चन अवयवी वर्तते तन्तुषु वर्तते कोशः असेः भिन्नः तद्वत् पटोपि तन्तुभ्यः भिन्नः पटः तन्तुषु वर्तते
कथं वर्तते इत्युक्ते तत्र पटस्य अग्रभागे विद्यमानेषु तत्रत्येषु तन्तुषु वर्तते, मध्यभागः तत्रत्येषु तन्तुषु वर्तते, अयं भागः आरम्भभागः अत्रत्येषु तन्तुषु वर्तते। इदमेव अवयवशः समस्तेषु वर्तेत। पटस्यापि अवयविनः अपि अनेके भागाः कल्पनीयाः। अवयविनः एकैकः भागः एकैकस्मिन् अवयवे वर्तते। भवति सम्यगेव। अवयवी एकदेशस्य प्रत्यक्षमपि अवयवी प्रत्यक्षमेव खलु, एकदेशेन अवयवी प्रत्यक्षीक्रियते। सम्यगेव, तदैव अस्माकम् अनुभवः। यत्किञ्चित् अवयवी दृश्यते एकदेशेनैव प्रत्यक्षीक्रियते, परन्तु प्रत्यक्षीक्रियमाणस्तु अवयवी एव। अतः अवयवी प्रत्यक्षं जातम्। आम् न भवति, सम्यगेव। न इदानीं तदपि नापेक्षते, यथा व्यासज्य वर्तते इत्यपि नोक्तम्। इदानीम् अवयविनः अनेके भागाः सन्ति खलु भोः, अवयविनः अनेके भागाः सन्ति खलु। आं सम्यक्, सत्यं, सम्यक् सम्यक् तद् सम्यक् एवं। यः भागः येषु अवयवेषु तिष्ठति तेषाम् अवयवानां प्रत्यक्षं भवत्येव, प्रत्यक्षं भवति, शक्यते। सम्यक्। तर्हि कल्पना अवगता खलु। अवयविनः अनेके भागाः सन्ति खलु, ते भागाः तस्मिन् तत्र प्रदेशे विद्यमानेषु अवयवेषु तिष्ठति। अवयविनः अनेके भागाः सन्ति, ते भागाः तत्तद्भागेषु विद्यमानेषु अवयवेषु तिष्ठति। एवञ्च अन्ततो गत्वा समस्तेषु तन्तुषु पटस्तिष्ठति इति वक्तुं शक्यते। इत्युक्ते सम्यक् उक्तम् इति भाति, परन्तु तदपेक्षया सूक्ष्मेक्षिकया खण्डनं करोति। किं खण्डनं नाम, अवयविनः अनेके भागाः सन्ति, तत्तद्भागविशिष्टः अवयवी तत्तदवयवेषु तिष्ठति इति खलु भवता उक्तम्। अवयविनः अनेके भागाः सन्ति, तत्तद्भागविशिष्टः सः अवयवी तत्तत् तन्तुषु तिष्ठति तत् इति खलु भवता उक्तं। कोऽयम् अवयविनः भागो नाम, अवयविनः भागो नाम कः? यदि अवयवाः एव अवयविनः भागः तर्हि प्रयोजनं नास्ति। अवयविनः भागो नाम अवयवाः एव इति न वक्तव्यं। तत् किं तत् देशपरिच्छिन्नो भागो नाम देशस्तु परिच्छेदकः, परिच्छिन्नः भागो नाम कः? अवयव एव वा अथवा तदा अन्यो वा? तर्हि गतम्। अवयवापेक्षया अन्योपि अवयवः भागः तत्र अस्ति इति कल्पनीयं। तर्हि पुनः अनवस्था एव। यदि अवयवा एव अवयविनः भागाः तर्हि कोशदृष्टान्तः गतः। कोशदृष्टान्तो नाम असिकोशदृष्टान्तः। असिकोशदृष्टान्तं पश्यतु। असिनः अग्रभागः कोशस्य अग्रभागेन सम्बद्धः। असिनः इति न वक्तव्यम्, असेः। असिः असि असयः पुल्लिङ्गशब्दः परन्तु नकारान्तशब्दो न। एवम् असेः अग्रभागः कोशस्य अग्रभागेन सम्बद्धः, मध्यभागः मध्यभागेन इति भवता व्यवस्था कृता। तत्र कोऽर्थः? असेः अग्रभागो नाम असेः अग्रावच्छिन्नाः अवयवाः इत्यर्थः खलु। तर्हि असेः स्वकीयाः अवयवाः सन्ति। असिः इति अन्यः अवयवी, कोशोऽप्यन्यः अवयवी। तर्हि असिरूपस्य अवयविनः अग्रभागो नाम कोऽर्थः? अग्रावच्छिन्नाः अग्रदेशपरिच्छिन्नाः अवयवाः इत्यर्थः खलु। अस्यारम्भकाः ये अवयवाः अग्रदेशपरिच्छिन्नाः, असेः आरम्भकाः ये अवयवाः ते असिनः अवयवाः, असेः अवयवाः। एवं कोशस्यापि केचन अवयवाः अग्रभागपरिच्छिन्नाः अवयवाः। अनयोः अवयवयोः सम्बन्धो वर्तते इत्येव, संयोगसम्बन्धः तावदेव। ज्ञायते खलु। असेः
यः अग्रभागपरिच्छिन्नाः अवयवाः कोशस्यापि ये अग्रभागपरिच्छिन्नाः अवयवाः तेषाम् अवयवानां संयोगो वर्तते इति वत् भवता यदि कल्प्यते तर्हि अवयविनः अग्रभागावच्छिन्नाः केचन अवयवाः नाम पटस्य अग्रभागावच्छिन्नाः केचन अवयवाः तन्तोश्च अग्रभागावच्छिन्नाः केचन अवयवाः तेषाम् अवयवानां परस्परं संयोगो वर्तते इति भवता उक्तं स्यात् असिकोशन्यायेन यदि व्यवस्थाप्यते तर्हि भवदीयसिद्धान्तः तथा नास्ति अनवस्था च स्यात् कुतः अनवस्था इत्युक्ते अग्रभागः इति अग्रभागो नाम अन्यः कश्चन अवयवः अग्रावच्छिन्नाः किम् अग्रदेशपरिच्छिन्नः पटस्य भागो नाम कः पटस्य अग्रदेशपरिच्छिन्नः भागः इत्यस्य कोऽर्थः आरम्भकावयवापेक्षया अन्यः कोऽपि अवयवः इत्युच्यमाने इतोपि प्रष्टव्यमस्ति तदुपरि अपि अयमेव समानप्रश्नो भवति तदा तस्यापि पुनः अन्यः अवयवः तस्यापि पुनः अन्यः अवयवः इति अवयवविश्रान्तिर्न स्यात् इति कृत्वा अनवस्था एव इदमेव आपाद्यते सम्यक् अवगन्तव्यम् अन्यथा इदं किमुक्तम् इति न वैशेषिकस्य उपरि आपाद्यते किं क्रियते तर्हि भवता अवयवी अन्यः अवयवः अन्यः इति उच्यते चेत् तदुपरि दूषणमुच्यते अवयवः अन्यः अवयवी अन्यः अवयवी अवयवे वर्तते इत्युक्तं तदुपरि प्रश्नः कृतः किं व्यासज्ये वर्तते वा प्रत्येकं वर्तते वा इति उभयमपि वक्तुं न शक्यते तर्हि अवयवशः समस्तेषु वर्तते इत्युक्तं खलु तस्य उपरि इदानीं दूषणं कृतं पश्यन्तु अथ अवयवशः समस्तेषु वर्तेत तदा अपि आरम्भकावयवव्यतिरेकेण अवयविनः अवयवाः कल्प्येरन् अवयवी समस्तेषु अवयवेषु वर्तितुं स्वकीय आरम्भक अवयवान् विहाय नाम आरम्भक अवयवा एव इदानीम् आधारभूता खलु आरम्भक अवयवेषु अवयविनः वर्तनाय अन्यः कश्चन अवयवः कल्पनीयः स्यात् भागः नाम अग्रभागावच्छेदेन वर्तते इत्युच्यते खलु तत्र भागो नाम कः अन्यः अवयवः इत्युच्यते चेत् आरम्भकावयवव्यतिरेकेण अवयविनः अवयवाः अन्ये अवयवाः कल्प्येरन् यैरारम्भकेषु अवयवेषु अवयवः अवयवशः अवयवी वर्तेत नाम अवयवी स्व अवयवेषु अवयवशो वर्तते इति खलु वक्तव्यम् अवयवशो वर्तते इति वक्तुं सः कः अवयवः अन्यश्चेत् अनवस्था अवयवी वर्तेत कोशावयवव्यतिरिक्तैर्हि अवयवैः असि कोशं व्याप्नोति कोशावयवव्यतिरिक्तैः हि अवयवैः असि हि कोशं व्याप्नोति असि हि कोशं व्याप्नोति इत्युक्ते कथं व्याप्नोति कोशावयवव्यतिरिक्तैः अस्य वयवैः असेः केचन अवयवाः सन्ति ते कोशस्य आरम्भक अवयवापेक्षया व्यतिरिक्ताः अवयवाः तैः अवयवैः असि हि कोशं व्याप्नोति इतिवत् तन्त्वात्मकैः अवयवैः व्यतिरिक्ताः ये पटस्य अन्ये केचन अवयवाः तैः अवयवैः पटः तन्तुषु व्याप्नोति इति वक्तव्यम् आपतति तथा च तन्त्वपेक्षया पटस्य अन्ये अवयवाः कल्पनीयाः आपद्यन्ते अनवस्था चैवं प्रसज्येत तेषु अतिरिक्तैर्ह्यवयवैः असि को अनवस्था चैवं प्रसज्येत तेषु अवयवेषु वर्तयितुम् अन्येषाम् अवयवानां कल्पनीयत्वात् इत्युक्ते तन्तुषु वर्तनाय पटस्य अन्ये अवयवाः कल्पिताः तेषाम् अवयवानां पटेन सह कः सम्बन्धः पुनः समवायसम्बन्धः इति वक्तव्यं ते च अवयवाः पटेन भिन्नाः वा अभिन्नाः वा भिन्ना एव इति वक्तव्यं तर्हि भिन्नेषु तेषु अवयवेषु इदानीं नूतनतया कल्पितेषु अवयवेषु पटस्य वर्तनाय अवयवशो वर्तते वा समग्रतया वर्तते अयमेव प्रश्नः अवतरति तत्र वर्तनाय अन्ये अवयवाः कल्प्यन्ते तर्हि अनवस्था भवति अथ प्रत्यवयवं वर्तेत इदानीं प्रत्यवयवम् इत्युक्ते व्यासज्य वर्तते इति न अवयवी प्रत्यवयवं वर्तते
इत्युच्यते चेत् तदा एकत्र व्यापारे अन्यत्र अव्यापारः स्यात्। इदं बहुदुक्तमपि अनेकावयवी उपलब्धिः स्यात्। अनेकावयवी उपलब्धिः स्यात्। यदि प्रत्येकं तन्तुषु पृथक् पटो वर्तते तर्हि सहस्रतन्तुभिरारब्धे पटे सहस्रपटोपलब्धिः स्यात्। तद्वारणाय भवता कश्चित् प्रतिबन्धकभावः कल्पनीयः स्यात्। इत्युक्ते सहस्रतन्तुभिरारब्धे पटे यद्यपि पटः प्रत्येकं तन्तुषु वर्तते तथापि एकस्मिन् पटे उपलभ्यमाने अन्येषां पटानाम् उपलब्धिर् न भवति। एकपटोपलब्धिः पटान्तरोपलब्धिं प्रति प्रतिबन्धकः। किमपि कल्पयितुं शक्यते, अनुभवानुसारेण कल्पनीयं स्यात्। अथवा एक एव पटः प्रत्येकं वर्तते। एक एव पटः खलु प्रत्येकं वर्तते। पटस्तु एक एव परन्तु प्रत्येकं वर्तते। कोऽपि अर्थो नास्ति तस्य। प्रत्येकं वर्तते इत्युच्यते चेत् अनेक नाम आपादनं न शक्यते इति तेन उच्यते। यतोहि तथा न भवदुक्त आपत्तिः न सम्भवति। यतोहि अनेकपटोपलब्धिः स्यात् इति न वक्तव्यं। यतोहि एक एव पटः अनेकेषु तन्तुषु प्रत्येकं वर्तते इति खलु उक्तम्। एकत्वम् इति न वक्तव्यम्। एकत्वम् अनेकेषु न वर्तते खलु। अत्र उदाहरणं नास्ति, उदाहरणं किमपि नास्ति। एवम् एकं कल्पनम्। एक एव पटः अनेकेषु तन्तुषु प्रत्येकं वर्तते। इदानीम् एक एव पटः इति कृत्वा अनेकपटोपलब्धिः स्यात् इति आपादयितुं न शक्यते। परन्तु एकस्मिन् पटे खण्डपटः इति नूतनं द्रव्यं न स्यात् इति तन्तोः निष्कासे सति द्रव्यान्तरम् उत्पद्यते इति उच्यते खलु तेन तन्न भवति। एक एव पटः अनेकेषु तन्तुषु प्रत्येकं समवेतः इति चेत् स एव पटः इदानीमपि तिष्ठति। नष्टः इति कथं व्यवहारः भवतु। अत्र भाष्यकाराः समीचीनाम् आपत्तिं प्रयच्छन्ति, क्लेशः एव नास्ति। अथ प्रत्यवयवं वर्तेत तदा एकत्र व्यापारे अन्यत्र अव्यापारः स्यात्। तावदेव। एकत्र व्यापारे अन्यत्र अव्यापारः स्यात्। न हि देवदत्तः सृघ्ने सन्निधीयमानः तदहरेव पाटलीपुत्रेपि सन्निधीयते इति। तत्र एवं कल्पयितुं न शक्यते इत्येव। सृघ्नः इति देशविशेषः। मूर्तपदार्थस्य एकत्र विद्यमानस्य अन्यत्र अविद्यमानता इति नियमः अस्ति। मूर्तपदार्थः अयं पदार्थः अत्र वर्तते चेत् अत्र न वर्तते। युगपद् अनेकत्र वर्तितुं न शक्यते खलु मूर्तपदार्थेन। तर्हि अवयवी पटः मूर्तपदार्थः। सः यदा एकस्मिन् तन्तौ वर्तते तदा एव अन्यस्मिन् तन्तौ वर्तते इति न वक्तुं शक्येत। यदि प्रत्येकं वर्तते चेत् अयं क्लेशः। एकस्मिन् तन्तौ प्रत्येकं वर्तते चेत् अन्यत्रापि वर्तते इति न वक्तुं शक्येत। तर्हि अन्यत्र तन्तौ अन्यतन्त्ववच्छेदेन पटकार्यं न स्यात्, आवरणादिकं न स्यात्। यस्मिन् तन्तौ पटः इदानीं वर्तते तस्मिन्नेव तन्तौ पटकार्यं भवति, न तु तन्त्वन्तरे इति। तदेव उक्तम्। अन्यत्र अव्यापारः स्यात् इति। पटेन कर्तुं शक्यं कार्यम् अन्यत्र न स्यात्। यतः प्रत्येकं तत्रैव खलु अस्ति, न अन्यत्र। तत्रापि अस्ति अन्यत्रापि अस्ति इति न वक्तुं शक्यते, न शक्यते। यतः मूर्तत्वात्, मूर्तस्य अनेकदेशता विरोधः। युगपद् अनेकत्र सन्निधातुं न शक्यते। तदर्थम् उदाहरणम् उक्तं। न हि देवदत्तः सृघ्ने सन्निधीयमानः। सृघ्नः इति देशविशेषः। देवदत्तः सृघ्ने सन्निधीयते यदा प्रत्येकं, तदानीं पाटलीपुत्रेपि सन्निधीयते इति वक्तुं न शक्यते। युगपद् अनेकत्र वृत्तौ अनेकत्वप्रसङ्गः स्यात्। यदि युगपत् अनेकत्र वर्तते तर्हि अनेकत्वम् इत्येव आयाति, एकपटः इति न स्यात्। तदानीम् अनेकपटोपलब्धिः स्यात्, तद् आपादयितुं शक्यते। युगपत् मूर्तपदार्थः अनेकत्र प्रत्येकं वर्तते इति उच्यते चेत् सः मूर्तपदार्थः एको न इत्येव आयाति। तर्हि पटे एकत्वप्रतीतिर्न स्यात्। पटे एकत्व वस्तुगत्या पटे एकत्वं नास्ति एव। एको धान्यराशिः इतिवत् प्रतीतिः भवता उपपादनीया स्यात्। एतत् सर्वं भवदीयमतं न। धान्यराशौ यद्यपि एकत्वं नास्ति, धान्यराशिः राशौ अस्ति, धान्येषु नास्ति।
तथापि राशौ विद्यमानम् एकत्वम् आदाय व्यवहार एकः धान्यराशिः इत्युच्यते राशौ अस्ति समुदायः एकः तस्मात् अनेके पटाः सन्ति यद्यपि तथापि समुदायः एकः इति कृत्वा एकः पटः इति व्यवहारः इत्येवं किमपि किमपि कल्पनीयं स्यात् तत्सर्वं गौरवावहं कल्पनम् अनेके पटाः सन्ति इति कल्पनीयं गौरवावहं खलु कल्पनमिदं भवानपि नाङ्गीकरोति इदं सर्वम् आलोचनीयम् इति भिन्न अवयवावयविनोर्भेदाङ्गीकारे सर्वमेतत् पर्यालोचनीयम् इत्येव गोत्वा इदानीम् अग्रे एका कल्पना गोत्वादिवत् प्रत्येकपरिसमाप्तेर्न दोष इति चेत् प्रत्येक भोः पटः पटस्य प्रत्यवयवं परिसमाप्तिरस्ति गोत्वादिवत् गोत्वं प्रत्येकपरिसमाप्तं प्रत्येकपरिसमाप्तं नाम प्रत्येकवृत्ति इत्यर्थः तथापि एकत्वमस्ति प्रत्येकस्मिन् घटे घटत्वमस्ति प्रत्येकस्मिन् गवि गोत्वमस्ति व्यास गोत्वं न व्यास जातिर्न व्यासज्यवृत्तिः सर्वेषु घटेषु घटत्वं व्यासज्यवृत्ति चेत् घटत्वस्य उपलब्ध्यर्थं सर्वेषां घटानाम् उपलब्धिरावश्यकी स्यात् परन्तु तथा न प्रत्येकस्मिन् घटे घटत्वं वर्तते खलु तथापि घटत्वम् एकं खलु तद्वत् प्रत्येकस्मिन् अवयवेपि पटो वर्तते तथापि पटः एकः एवमुच्यताम् पटः अस्ति पटत्वं न पटः अस्ति तथापि पटः एकः आगतः इदानीं दृष्टान्तः आगतः एवं भवतु इति चेत् इदमेव गोत्वादिवत् प्रत्येकं परिसमाप्तेर्न दोषः इति चेत् न तथा प्रतीत्यभावात् एवं प्रतीतिरस्ति चेत् तथा कल्पयितुं शक्यते तदभावे तथा कल्पयितुं न शक्यते इत्युक्ते अयमपि घटः अयमपि घटः अयमपि घटः इति प्रतीतिरस्ति प्रत्येकस्मिन्नपि घटे घटत्वप्रकारकप्रतीतिरस्ति अयमपि घटः इति तद्वत् एकैकं तन्तुमादाय अयमपि तन्तुः पटः अयमपि तन्तुः पटः अयमपि तन्तुः पटः इति प्रतीतिर्नास्ति यदि एवं स्यात् तदा प्रत्येकं परिसमाप्तिः गोत्वन्यायेन घटत्वन्यायेन वक्तुं शक्यते तथा नास्ति तस्मात् तथा प्रतीत्यभावादेव इदमपि कल्पनं न शक्यते तार्किकेण एवं नोच्यते च यदि गोत्वादिवत् प्रत्येकं परिसमाप्तः अवयवी स्यात् यथा गोत्वं प्रतिव्यक्तिप्रत्यक्षं गृह्यते एवं अवयव्यपि प्रत्यवयवं प्रत्यक्षं गृह्येत इति अपरा आपत्तिः गोत्वस्य प्रत्यक्षाय एकः गौः पर्याप्तः खलु एकां गां दृष्ट्वापि गोत्वं प्रत्यक्षीक्रियते तद्वत् एकं तन्तुं दृष्ट्वापि पटप्रत्यक्षं स्यात् पटत्वप्रत्यक्षं न पटप्रत्यक्षं स्यात् एकं तन्तुं दृष्ट्वा पटप्रत्यक्षं स्यात् न भवति खलु तथा तस्मात् तथा प्रतीतिर्नास्ति अतः इयमपि कल्पना सम्भवति यदि गोत्वादिवत् प्रत्येकं परिसमाप्तः अवयवी स्यात् यथा गोत्वं प्रतिव्यक्तिप्रत्यक्षं गृह्यते एवं अवयवी अपि प्रत्यवयवं प्रत्यक्षं गृह्येत नैवं न चैवं गृह्यते नियतं गृह्यते कदाचित् गृह्येत अपि नियमेन न गृह्यते खलु इति न चैवं नियतं गृह्यते प्रत्येकपरिसमाप्तौ च अवयविनः तत्र किं भवति पट एव अयम् इति मानान्तरेण निश्चितं चेत् कदाचित् एकं तन्तुं दृष्ट्वा पटः तत्र अस्ति इति प्रत्यक्षम् उच्यते तत् प्रत्यक्षमिति स्वीकृत्य पटस्य अग्रभागमात्रं दृष्ट्वा कदाचित् पटः अस्ति प्रत्यक्षं मया दृष्टम् इति उच्यते खलु तत् स्वीकर्तव्यं परन्तु एवमेव तिष्ठते पटः अस्ति तादृशम् अनुभवं स्वीकृत्य तथापि तथैव किञ्चित् क्लेशः अस्ति तथापि कथञ्चित् प्रत्यक्षम् इत्युच्यते चेदपि नियमेन एवं न गृह्यते परन्तु नियमेन तत्र एकं घटं दृष्ट्वा घटत्वं गृह्यते एकं घटं दृष्ट्वा नियमेन घटत्वं गृह्यते एकं तन्तुं दृष्ट्वा कदाचित् पटः गृह्यते इति भवता उच्यते चेदपि नियमेन न गृह्यते
अतः नियमेन इति उक्तं प्रत्येकपरिसमाप्तौ च अवयविनः कार्येण अधिकारात् तस्य च एकत्वात् शृङ्गेणापि स्तनकार्यं कुर्यात् उरसा च पृष्ठकार्यम् इति आपत्यन्तरं दीयते प्रत्येकपरिसमाप्तौ च अवयविनः अवयवी प्रत्येकम् अवयवे परिसमाप्तः इत्युक्ते पूर्णरूपेण स्थितः इति परिसमाप्तः इत्यस्य सः अर्थः स्वकीयेन पूर्णेन स्वरूपेण स्थितः इति यथा गोत्वं स्वकीयपूर्णेन रूपेण एकस्यां गवि अपि स्थितः खलु एवं खलु एकस्यामपि गवि गोत्वं पूर्णरूपेण स्थितं तद्वत् नाम गोत्वप्रयुक्तं यद्यत् कार्यं तत् एकस्यां गवि स्थितं सदपि गोत्वं निर्वहति गोत्वप्रयुक्तं यद्यत् कार्यं गोत्वविषयकप्रत्यक्षं वा यत्किञ्चित् भवतु विषयतासम्बन्धेन प्रत्यक्षं प्रति गोत्वस्य कारणत्वमस्ति एवञ्च गोत्वप्रयुक्तं यद्यत् कार्यं उपपादनीयमस्ति तत्सर्वं कर्तुं गोत्वं प्रभवति एकस्यां गविस्थितमपि प्रभवति खलु स्वविषयकप्रत्यक्षमिति वा स्वीक्रियतां कर्तुम् एकस्यां गविस्थितं गोत्वं प्रभवति नाम एकस्यां गवि उपलभ्यमानमेव गोत्वं प्रभवति तद्वत् पटः एकस्मिन् तन्तौ एव परिसमाप्तं प्रत्येकपरिसमाप्तं चेत् एकेन तन्तुना नाम एवं वक्तव्यं गोत्वस्य एकस्यां गवि इतोपि सम्यक् वक्तव्यं पश्यतु पूर्वोक्तापेक्षया गोत्वस्य प्रत्येकस्यां गवि परिसमाप्तिरस्ति इति कृत्वा एकैकोऽपि गौः गोत्वावच्छिन्नेन कर्तव्यं कार्यं कर्तुं प्रभवति गोत्वस्य विषये न वक्तव्यं गोः गोत्वावच्छिन्ना एकैका अपि गौः गोत्वप्रयुक्तं कार्यं गौः कर्तुं प्रभवति एवं खलु गोत्वावच्छिन्नेन यत्कार्यं कर्तव्यं तत्कार्यम् एकैका अपि गौः कर्तुं प्रभवति खलु तद्वत् एकैकोऽपि तन्तुः एकैकस्मिन्नपि तन्तौ पटस्य प्रत्येकं परिसमाप्तिरस्ति चेत् पटस्य प्रत्येकं परिसमाप्तेः सत्वादेव एकैकोऽपि तन्तुः पटकार्यं कुर्यात् पटेन यत् कर्तव्यं कार्यं तद् एकैकोऽपि तन्तुः कुर्यात् अथवा एकैकतन्तुवच्छेदेनापि पटः पटकार्यं कुर्यात् एकैकस्मिन् तन्तौ पटस्य प्रत्येकं परिसमाप्तिरस्ति इति कृत्वा एकैकतन्तुवच्छेदेनापि पटकार्यं पटः कुर्यात् तथा च शरीरेण कर्तव्यं कार्यम् एकैकावच्छेदेनापि कुर्यात् अन्यावयवेन कर्तव्यं कार्यम् अन्यावयवेनापि क्रियेत एतत् सर्वम् आपद्येत इति उच्यते उरसा पृष्ठकार्यं कुर्यात् पृष्ठेन च उरः कार्यं शृङ्गेणापि स्तनकार्यं कुर्यात् शृङ्गेण कर्तुं शक्यं कार्यं स्तनेनापि क्रियेत गौः शृङ्गेण किञ्चित् कार्यं करोति स्तनेन अन्यत् कार्यं करोति शृङ्गेण कर्तुं शक्यं कार्यं स्तनेनापि कुर्यात् प्रत्येकं परिसमाप्तः खलु इतोपि शृङ्गेपि गौरस्ति स्तनेपि गौरस्ति इत्युक्ते गवा यद्यत् किञ्चित् कार्यं क्रियते अवयविना नाम अवयवी पश्यतु गोत्वं न गौः अवयवी अस्ति इति वक्तव्यम् अवयवी स्वस्य एकैकावच्छेदेनापि यत्किञ्चित् कार्यं कर्तुं शक्नोति अवयवी चेत् गौः अवयवी सः अत्र अस्ति चेत् सः गौः स्वकीय एकैकावच्छेदेनापि अवयवावच्छेदनापि यत्किञ्चित् कार्यं कर्तुं शक्नोति तत्सर्वं सः गौः कर्तुं शक्नोति खलु सम्यक् वक्तव्यं गौः स्वकीय एकैकावच्छेदेन स्तनावच्छेदेन गौः किञ्चित् कार्यं करोति शृङ्गावच्छेदेन एकं कार्यं करोति पुच्छावच्छेदेन गौः एकं कार्यं करोति तथाविधः अयं गौः एकैकस्मिन् अवयवे पर्याप्तः इत्युक्ते पूर्णरूपेण तिष्ठति चेत् एकैकस्मिन् अवयवे पूर्णरूपेण आविर्भूतस्वरूपः सः गौः स्वकीय एकैक अवच्छेदेन यत्किञ्चित् कार्यं कर्तुं शक्नोति तत्सर्वं तद अवयवे कर्तुं शक्नुयात् तावत् दूरं गत्वा आपादनं कर्तव्यं तर्हि शृङ्गेणापि सः गौः स्तनकार्यं कुर्यात् एवम् इदमेव पृष्ठेनापि उरः कार्यम् उरसापि पृष्ठकार्यं कुर्यात् न चैवं दृश्यते तस्मात् प्रत्येकम् अवयवी परिसमाप्तः इत्यपि वक्तुं न शक्यते अस्तु तस्मात् समाप्तम् अयं वादः तत्कालं समाप्तः
इतः परं एवञ्च इदानीम् उपक्रमः कथम् आसीत् अवयवः तत्र पश्यन्तु कथं च कार्यम् अवयविद्रव्यं कारणेषु अवयवेषु कथं वर्तमानं कथं वर्तेत वर्तनाय केचन प्रकाराः भवन्ति खलु सम्भाविताः प्रकाराः सर्वे परीक्षिताः एकैकेवपि प्रकारः उपपादयितुं न शक्यते तर्हि केन प्रकारेण अवयवी अवयवे वर्तते केनापि प्रकारेण न वर्तते इत्युक्ते अवयवी अवयवभावः भेदमादाय न व्यवस्थापनीयः इति आगतम् इदमेव अस्तु